ॐ श्री शनैश्चर स्तोत्रम्। निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। दातारं सर्वभव्यानां भक्तानां भयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। अकालमृत्युहरणं मपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कालस्य वशगः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वं कालपुरुषं प्रणतोऽस्मि शनैश्चरम्। कालदेव जगत्सर्वं काल एव विलीयते कालरूप स्वयं शम्भु कालात्मा ग्रहदेवता। चण्डीसः सुखसंयुक्तो जिह्वया ललितः पुनः शतजस्तामसीसोभिः स्थिरात्मा विद्युतायुतः। नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यान्ते अष्टोत्तरशतं मनुमेनं जपेन्नरः। निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। दातारं सर्वभव्यानां भक्तानां भयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। अकालमृत्युहरणं मपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं
मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालस्य वशगः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वं कालपुरुषं प्रणतोऽस्मि शनैश्चरम् कालदेव जगत्सर्वं काल एव विलीयते कालरूप स्वयं शम्भु कालात्मा ग्रहदेवता चण्डीसः सुखसंयुक्तो जिह्वया ललितः पुनः शतजस्तामसीसोभिः स्थिरात्मा विद्युतायुतः नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यान्ते अष्टोत्तरशतं मनुमेनं जपेन्नरः निमेषादिमहाकल्प कालरूपं च भैरवम् मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् दातारं सर्वभव्यानां भक्तानां भयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् सर्वेषामेव भूतानां सुखदं शान्तमव्ययम् मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् अकालमृत्युहरणं मपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालस्य वशगः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वं कालपुरुषं प्रणतोऽस्मि शनैश्चरम् कालदेव जगत्सर्वं काल एव विलीयते कालरूप स्वयं शम्भु कालात्मा ग्रहदेवता चण्डीसः सुखसंयुक्तो जिह्वया ललितः पुनः शतजस्तामसीसोभिः स्थिरात्मा विद्युतायुतः नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यान्ते अष्टोत्तरशतं मनुमेनं जपेन्नरः निमेषादिमहाकल्प कालरूपं च भैरवम् मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् दातारं सर्वभव्यानां भक्तानां भयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् सर्वेषामेव भूतानां सुखदं शान्तमव्ययम् मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कारणं सुखदुःखानां भावाभावस्वरूपिणं
मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् अकालमृत्युहरणं मपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् दुर्निरीक्षं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालस्य वशगः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वं कालपुरुषं प्रणतोऽस्मि शनैश्चरम् कालदेव जगत्सर्वं काल एव विलीयते कालरूप स्वयं शम्भु कालात्मा ग्रहदेवता चण्डीसः सुखसंयुक्तो जिह्वया ललितः पुनः शतजस्तामसीसोऽभि स्थिरात्मा विद्युतायुतः नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यान्ते अष्टोत्तरशतं मनुमेनं जपेन्नरः निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् दातारं सर्वभव्यानां भक्तानां भयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् अकालमृत्युहरणं मपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् दुर्निरीक्षं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालस्य वशगः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वं कालपुरुषं प्रणतोऽस्मि शनैश्चरम् कालदेव जगत्सर्वं काल एव विलीयते कालरूप स्वयं शम्भु कालात्मा ग्रहदेवता चण्डीसः सुखसंयुक्तो जिह्वया ललितः पुनः शतजस्तामसीसोऽभि स्थिरात्मा विद्युतायुतः नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यान्ते अष्टोत्तरशतं मनुमेनं जपेन्नरः निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् दातारं सर्वभव्यानां भक्तानां भयङ्करं मृत्युञ्जयं महाकालं
नमस्यामि शनैश्चरम् कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् सर्वेषामेव भूतानां सुखदं शान्तमव्ययम् मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् अकालमृत्युहरणं मपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालस्य वशगः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वं कालपुरुषं प्रणतोऽस्मि शनैश्चरम् कालदेव जगत्सर्वं काल एव विलीयते कालरूप स्वयं शम्भु कालात्मा ग्रहदेवता चण्डीसः सुखसंयुक्तो जिह्वया ललितः पुनः शतजस्तामसीसोऽभि स्थिरात्मा विद्युतायुतः नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यान्ते अष्टोत्तरशतं मनुमेनं जपेन्नरः निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् दातारं सर्वभव्यानां भक्तानां भयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् सर्वेषामेव भूतानां सुखदं शान्तमव्ययम् मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् अकालमृत्युहरणं मपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालस्य वशगः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वं कालपुरुषं प्रणतोऽस्मि शनैश्चरम् कालदेव जगत्सर्वं काल एव विलीयते कालरूप स्वयं शम्भु
कालात्मा ग्रहदेवता चण्डीसः सुखसंयुक्तो जिह्वया ललितः पुनः शतजस्तामसीसोभिः स्थिरात्मा विद्युतायुतः नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यान्ते अष्टोत्तरशतं मनुमेनं जपेन्नरः निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् दातारं सर्वभव्यानां भक्तानां भयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् सर्वेषामेव भूतानां सुखदं शान्तमव्ययम् मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् अकालमृत्युहरणं मपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालस्य वशगः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वं कालपुरुषं प्रणतोऽस्मि शनैश्चरम् कालदेव जगत्सर्वं काल एव विलीयते कालरूप स्वयं शम्भु कालात्मा ग्रहदेवता चण्डीसः सुखसंयुक्तो जिह्वया ललितः पुनः शतजस्तामसीसोभिः स्थिरात्मा विद्युतायुतः नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यान्ते अष्टोत्तरशतं मनुमेनं जपेन्नरः निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् दातारं सर्वभव्यानां भक्तानां भयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् सर्वेषामेव भूतानां सुखदं शान्तमव्ययम् मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् अकालमृत्युहरणं मपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं
नमस्यामि शनैश्चरम् दुर्निरीक्षं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालस्य वशगः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वं कालपुरुषं प्रणतोऽस्मि शनैश्चरम् कालदेव जगत्सर्वं काल एव विलीयते कालरूप स्वयं शम्भु कालात्मा ग्रहदेवता चण्डीसः सुखसंयुक्तो जिह्वया ललितः पुनः शतजस्तामसीसोऽभि स्थिरात्मा विद्युतायुतः नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यान्ते अष्टोत्तरशतं मनुमेनं जपेन्नरः निमेषादिमहाकल्प कालरूपं च भैरवम् मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् दातारं सर्वभव्यानां भक्तानां भयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् अकालमृत्युहरणं मपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् दुर्निरीक्षं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालस्य वशगः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वं कालपुरुषं प्रणतोऽस्मि शनैश्चरम् कालदेव जगत्सर्वं काल एव विलीयते कालरूप स्वयं शम्भु कालात्मा ग्रहदेवता चण्डीसः सुखसंयुक्तो जिह्वया ललितः पुनः शतजस्तामसीसोऽभि स्थिरात्मा विद्युतायुतः नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यान्ते अष्टोत्तरशतं मनुमेनं जपेन्नरः निमेषादिमहाकल्प कालरूपं च भैरवम् मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् दातारं सर्वभव्यानां भक्तानां भयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं
नमस्यामि शनैश्चरम् सर्वेषामेव भूतानां सुखदं शान्तमव्ययम् मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कारणं सुखदुःखानां भावाभावस्वरूपिणम् मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् अकालमृत्युहरणं मपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् दुर्निरीक्षं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालस्य वशगः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वं कालपुरुषं प्रणतोऽस्मि शनैश्चरम् कालदेव जगत्सर्वं काल एव विलीयते कालरूप स्वयं शम्भु कालात्मा ग्रहदेवता चण्डीसः सुखसंयुक्तो जिह्वया ललितः पुनः शतजस्तामसीसोऽभि स्थिरात्मा विद्युतायुतः नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यान्ते अष्टोत्तरशतं मनुमेनं जपेन्नरः निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् दातारं सर्वभव्यानां भक्तानां भयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् सर्वेषामेव भूतानां सुखदं शान्तमव्ययम् मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् अकालमृत्युहरणं मपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् दुर्निरीक्षं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालस्य वशगः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वं कालपुरुषं प्रणतोऽस्मि शनैश्चरम् कालदेव जगत्सर्वं काल एव विलीयते कालरूप स्वयं शम्भु कालात्मा ग्रहदेवता चण्डीसः सुखसंयुक्तो जिह्वया ललितः पुनः शतजस्तामसीसोऽभि स्थिरात्मा विद्युतायुतः नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यान्ते अष्टोत्तरशतं मनुमेनं जपेन्नरः
यः पठे शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः तस्य मृत्योर्भयं नैव शतवर्षावधि प्रिये। ॐ श्री शनैश्चर स्तोत्रम्। श्री शनैश्चरार्पणमस्तु। ॐ श्री शनये नमः।